अङ्गं हरि पुळगभूषणमाश्रयन्दी वृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधी वदने मुरारे पाप्रणिहितानि गदा गदानि मालादृशोर्मधुकरीव महोत्पलेया सामी श्रियं दिशदु सागरसम्भवाय आ मीलितार्थमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् वेन्म भुजङ्गशयङ्गनाय बाहुन्दरे मधुजितश्रुत कौस्तु हारावलीव हरिनीलमयी विभादी कामप्रदा भगवदोपि कडक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदारसि कैडभारे धाराधरे स्फुरदिया तडिदङ्गने वा माधुसमस्त जगदा महनीयमक्षी भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पतम् प्रतमधक् खलु यल् मङ्गल्यभाजि मधुमादिनि मन्मथेन मय्या पदे तदिह मन्धर मन्दाक्षसाक्षि मकराकरकन्यकाया दद्यादयानुपवने द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो निषण्णे दुष्कर्म कर्ममपनेयचिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाभिशिष्टमतयोऽपि यया याद दयाद्रा। ൃഷ്ട വിഷ്ടപദം സുലഭം ലഭന് തേ ദൃഷ്ടി പ്രഹൃഷ്ടവലോദര ദശിഷ്ട മമ പുഷ് ബിഷ്ടരാ ഗിർദി ഗരുഡധ സുന്ദരീരി ശാകും ശശി ശേഖര വല്ല ഭേദി സൃഷ്ടി സ്ഥിതി പ്രളയ കെളിഷു സംസ്ഥിതമസ്ത്രവനൈക്കുരോസ് തരുണ്യ सुत्यै नमोऽस्तु शुभकर्मफलप्रसूते रेते नमोऽस्तु रमणीयगुणाश्रयायै शक्ते नमस्तु शतपत्र निकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तम